आवर्तनो निवृत्तात्मा संवृत संप्रवर्तन असंवर्तको वक्री अनिरोधरणीधर सुप्रसादा प्रसन्नात्मा विश्वसृक् विश्वभुक्विभो सत्कर्ता सत्कृतः साधु नारायणो नरः असंज्ञेयो प्रमेयात्मा विशिष्टात्मा सुविसागरः सुरोरुतरो वाग्मी महेन्द्रो वसुदो नैतरूपो भगवन्रूपः श्रीविश्वप्रकाशनः ओजस्वेदो विरः प्रकाशात्मा प्रतापनः रुद्रस्वसाक्षरो मन्त्रः चन्द्रां श्रीभास्करद्युतिः अमृतां शुभो मातु शशिबिन्दुश्रेष्ठः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनमयो महाश्रमः अदृश्योऽयक्षरूपश्च सहस्रजिनन्दति इष्टो विशिष्टश्रीश्रेष्ठः श्रीखण्डेन विरोचः पुनः क्रोधकृतः विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदोपासमानुजः अपामीरविश्वानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो प्रभद्भानो आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिद्गणेश्वरः अनुकूलः सदावर्तः पद्मे पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भः शरीरभृत् महर्षिरुद्धो वृद्धात्मा महाक्षो गर्भर्वजः अतुलस्य नभो भीमा समयज्ञो अविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् सन्नित्ययः ईश्वरो रोहितो मार्गो केतुर्दामोदरः सः महीधरो महाभागो वेगवान् अमिताशनः उद्भवक्षो ब्रह्मो देवः श्रीगर्भः परमेश्वरः कारणं कर्ता विकर्ता गहनो वः व्यवसायो व्यवस्थानः संस्थानः स्थानको वः परग्री परमस्पष्टः तुष्टः पुष्टः सुरेक्षणः रामो विरामो विरजो न्यायो वीर्यो नयो नयः देवशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणः प्रणवः प्रभुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धो नन्दो महाकोशो महानन्दः अनिर्विण्णस्तविष्टो धर्मरूपो महामगः नक्षत्रदेवी नक्षत्रे क्षमाक्षामसमीरणः यज्ञैषो महेन्द्रस्य करुशक्रं सदागति सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः अविज्ञाता सहस्रांशो विधाता गुणलक्षणः नमस्ते देवी सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भूता कविन्द्रो भूरिदक्षिणः सोमको कृतपस्सोमः पुरुषित्पुरुषत्तमः विनयो जय सत्यसन्धो दासाभ्रसात्पदाम्पतिः